भर्तृहरि नीति शतकम् अथ परोपकार पद्धति भवन्ति नम्रास्तरवः फलोद्गमैर् नवाम्बुभिर्दूर विलम्बिनो घनाः अनुद्धता सात् पुरुषा समृद्धिभिः स्वभावै वैश्य परोपकारिणाम् श्रोत्रं श्रुतेनैव न कुण्डलेन दानेन पाणिर्न तु कङ्कणेन विभाति कायः करुणाकुलानां परोपकारेण न चन्दनेन पद्माकरं दिनकरो विकचं करोति चन्द्रो विकासयति कैरवचक्रवालम् नाभ्यर्थितो जलधरोऽपि जलं ददाति संत स्वयं परहिते विहिताभियोगाः एते सत्पुरुषा परार्थ घटकाः स्वार्थान् परित्यज्ये सामान्यास्तु परार्थमुद्यम भृतः स्वार्थाविरोधेन ये तेमी मानुषराक्षसा परहितं स्वार्थाय निघ्नन्ति ये तु घ्नन्ति निरर्थकं परहितं ते के न जानीमहे पापान् निवारयति यो जयते हिताय गुह्यं निगोहति गुणान् प्रकटीकरोति आपद्गतं च न जहाति ददाति काले सन्मित्रलक्षणमिदं प्रवदन्ति सन्तः क्षीरेणात्मगतोदकाय हि गुणा दत्ता पुरातेऽखिलाः क्षीरोत्तापमवेक्ष्यतेन पयसा स्वात्मा कृशानौ हुतः गन्तुं पावकमुन्मनस्तदभवद् दृष्ट्वा तु मित्रापदं युक्तं तेन जलेन शाम्यति सतां मैत्री पुनस्त्वीदृशी एतास्वपीति केशवः कोलमितास्तदीयद्विषाम् एतश्च शरणार्थिनां शिखरिणाङ्गणाशेरते इतोऽपि वडवानलः सह समस्तसंवर्तकैः अहो विततमूर्जितं भरसहञ्च सिन्धोर्वपुः जातः कूर्मः स एकः पृथुभुवन भरायार्पितं येन पृष्ठं श्लाघ्यं जन्मध्रुवस्य भ्रमति नियमितं यत्र तेजस्विचक्रं सञ्जातव्यर्थपक्षाः परहितकरणे नोपरिष्टान्न चाधो ब्रह्माण्डोदुम्बरान्तर्मशकवदपरे जन्तवो जातनष्टाः तृष्णां छिन्धिभजक्षमां जहिमदं पापेरतिं मा कृथाः सत्यं ब्रूह्यनुयाहि साधुपदवीं सेवा स्वेद्वजनं मान्यान् मानय विद्विषोऽप्यनुनय प्रख्यापय प्रश्रयं कीर्तिं पालय दुःखिते कुरु दयाम् एतत्सतां लक्षणम्
मनसि वचसि काये पुण्य पीयूष पूर्णा त्रिभुवन मुपकार श्रेणी भी प्रीणयन्तः परगुण परमाणु पर्वती कृत्य नित्यं निज हृदय विकसन्तः संति संतक्यन्तः। नमः संस्कृताय। अगली पद्धति के साथ हम फिर आपके सामने उपस्थित होंगे। तब तक के लिए नमः संस्कृताय।